उपकारफलम्। वसन्तपुरनामके ग्रामे कान्तिवर्मा नाम कश्चन महाधनिकः आसीत्। तस्य सम्पत्तिः कियती अस्ति इति ग्रामे स्पष्टतया कोऽपि न जानाति स्म। तस्य गृहे अनेके सेवकाः आसन्। सर्वविधसुखसम्पत्तिः अपि आसीत्। तस्य पत्नी अनुकूला सुन्दरी चापि आसीत्। किन्तु दौर्भाग्यं नाम तयोः दाम्पत्योः अपत्यं न आसीत्। कान्तिवर्मणः पत्नी अपत्यस्य प्राप्त्यर्थम् अनेकविधानि व्रतानि आचरितवती आसीत्। बहुविधपूजाः च कृतवती आसीत्। उपवासादिकम् अपि श्रद्धया आचरितवती आसीत्। तथापि अपत्यं तु न जातम् आसीत्। एतस्य सर्वस्य कारणतः कान्तिवर्मा नितरां खिन्नः आसीत्। कदाचित् तं ग्रामं प्रति कश्चित् सन्यासी आगतवान्। सः सर्वत्र भ्रमणं कुर्वन् 3 दिनानि एकत्र तिष्ठति स्म। तेन यत् दीयते स्म तत् भक्तानाम् अपेक्षायाः पूरणे समर्थं भवति स्म। अतः सर्वे अहमहमिकया तत्समीपम् आगत्य विविधाः अपेक्षाः प्रकटयन्ति स्म। कान्तिवर्मा अपि तस्य सन्यासिनः समीपं गत्वा साष्टाङ्गं नमस्कृत्य स्वचिन्ताविषयम् उक्तवान्। तस्मिन् समये एव सन्यासी क्षीरं पिबन् आसीत्। तस्य क्षीरस्य स्वल्पं भागं कान्तिवर्मणे दत्त्वा, एतत् क्षीरं समग्रं भवतः पत्न्या सकृत् एव पातव्यम्। तदा भवतः इच्छा पूर्णा भविष्यति इति उक्तवान् सन्यासी। कान्तिवर्मा तत् क्षीरं स्वीकृत्य पत्न्यै दत्त्वा उक्तवान्, एतत् क्षीरं सकृत् एव पिबतु भवती इति। कान्तिवर्मणः पत्नी तत् क्षीरं स्वीकृत्य देवाय नैवेद्यरूपेण समर्प्य तीर्थम् इव क्षीरं हस्तेन स्वीकृत्य 2 वारं पीतवती। तस्य परिणामतः अचिरात् एव सा गर्भवती जाता। 9 मासाः अतीताः। अनन्तरं सा पुत्रीद्वयं प्रसूतवती। पुत्रीद्वयम् अपि सुन्दरम् आसीत्, परन्तु तयोः द्वयोः अपि एकैकः पादः नितरां बलहीनः आसीत्। अतः ताभ्यां द्वाभ्याम् अपि चलितुं न शक्यम् आसीत्। कान्तिवर्मा तयोः पुत्र्योः चिकित्सायाः निमित्तं बहु धनं व्ययीकृतवान्, परन्तु तेन किमपि प्रयोजनं न जातम्। यद्यपि तयोः उभयोः अपूर्वं सौन्दर्यम् आसीत्, तथापि अङ्गवैकल्यकारणतः तयोः बहु सङ्कोचः भवति स्म। तथापि कान्तिवर्मा प्रीत्या ते पालयति स्म। 12 वर्षाणाम् अनन्तरं पुनः सः एव सन्यासी तं ग्रामम् आगतवान्। तदा कान्तिवर्मा तस्य सन्यासिनः समीपं गत्वा तं साष्टाङ्गं नमस्कृत्य स्वकष्टं विस्तारेण निवेदितवान्। सन्यासी क्षणं यावत् नेत्रे निमील्य, यथा अहं सूचितवान् तथा न कृतवती भवतः पत्नी, अतः एतादृशी समस्या आगता। इदानीं मम समीपे एतत् कदलीफलम् अस्ति इति वदन् कदलीफलं किञ्चित् खादित्वा अवशिष्टं भागं कान्तिवर्मणे दत्तवान्। यस्यां पुत्र्यां भवतः विशेषानुरागः अस्ति तस्यै एतत् फलं ददातु इति उक्त्वा कान्तिवर्मणं ततः प्रेषितवान् च। कान्तिवर्मणा किं करणीयम् इति न ज्ञातम्। एतत् फलं
कस्यै पुत्र्यै दातव्यम् इति सः निश्चेतुं न शक्तवान्। यद्यपि द्वयोः पुत्र्योः अपि अङ्गवैकल्यम् अस्ति, तथापि सन्न्यासिना किमर्थम् एकस्यै एव फलं दत्तम्? एतेन प्रसादेन एकस्याः एव अङ्गवैकल्यम् अपगतं भवति चेत् अपरस्याः दुःखं खलु? एका एव पुत्री अङ्गविकलतारहिता भवति, अन्या च पुत्री यथा पूर्वम् एव तिष्ठति चेत् मम अपि दुःखं भवति किल? इत्येवं चिन्तयन् कान्तिवर्मा मार्गे गच्छन् आसीत्। तदा सः कस्याचित् रोदनध्वनिं श्रुतवान्। दूरे काचित् युवतिः एकस्य कूपस्य समीपे उपविश्य उच्चस्वरेण सगद्गदं रुदती आसीत्। तत्रैव स्थित्वा कश्चित् युवकः तस्याः सान्त्वनं कुर्वन् आसीत्। यदा कान्तिवर्मा तयोः समीपं गतवान्, तदा सः युवकः तं प्रार्थितवान्, स्वामिन्, भवान् वा एतां हितवचनानि वदतु। एषा कूपे पतामि इति वदन्ती अस्ति इति। किमर्थम् एषा कूपे पतितुम् इच्छति? इति कान्तिवर्मा कुतूहलेन तं युवकं पृष्टवान्। एषा युवतिः बाल्ये एव पार्श्वायुर्पीडिता आसीत्, अतः एषा चलितुं न शक्नोति स्म। एतां परिणेतुं कोऽपि न इष्टवान्, अतः अहम् एव दयया एतां परिणीतवान्। अहं प्रतिदिनम् एतस्याः आवश्यकम् उपचारं कृत्वा कार्यार्थं बहिः गच्छामि स्म। किञ्चित् कालं यावत् एवमेव प्रचलत्, किन्तु एषा पत्युः मम कष्टं सोढुं न शक्नोति स्म। मम कार्यं सर्वं पतिः एव करोति, अतः मम जीवनेन किमपि प्रयोजनं नास्ति इति विचिन्त्य एषा आत्महत्यां कर्तुम् उद्युक्ता अस्ति। एतस्मात् अन्यां कामपि परिणयेयम् इति एतस्याः चिन्तनम् अस्ति। एताम् अहं स्वेच्छया एव परिणीतवान् अस्मि। एतस्यां मम विशेषानुरागः अस्ति। यदि एषा मृता भविष्यति, तर्हि अहमपि मृतः भविष्यामि इत्यत्र नास्त्येव सन्देहः। भवान् वा एतां किञ्चित् बोधयतु इति उक्तवान् युवकः। तदा कान्तिवर्मा सन्न्यासिना दत्तं फलं ताभ्यां दत्त्वा तयोः कष्टं परिहर्तुम् इष्टवान्। तथा एव, एतत् फलं भवती खादतु इति वदन् तस्यै युवत्यै तत् फलं दत्तवान् च। सा युवतिः फलं यदा खादितवती, तदा अनुक्षणम् एव तस्यां महत् परिवर्तनं जातम्। सा उत्थाय कान्तिवर्मणं नमस्कृतवती। तस्याः पत्युः तु अतीव आश्चर्यं जातम्। भवतोः कष्टं परिहृतम्, भवद्भ्यां गृहं गन्तुं शक्यते इति उक्त्वा कान्तिवर्मा तौ उभौ अपि प्रेषयित्वा गृहं प्रति प्रस्थितवान्। मम कार्यं न संवृत्तम् इति कान्तिवर्मणः दुःखं जातं चेदपि मम कारणतः एकस्य परिवारस्य कष्टं परिहृतम् इति चिन्तयन् सः तृप्तिं प्राप्तवान्। यदा सः गृहं प्राप्तवान्, तदा तस्य उभे अपि पुत्र्यौ धावन्त्यौ तस्य समीपम् आगत्य तम् आलिङ्गितवत्यौ। तदा स्वसन्तोषम् अपि तृणीकृत्य अहं यत् परोपकारार्थं प्रवृत्तम् अभवन्, तस्य एव फलम् एतत् इति चिन्तयन् कान्तिवर्मा वर्णातीतम् आनन्दं प्राप्तवान्। कथा समाप्ता।